आदित्य हृदय स्तोत्र। ततो युद्ध परिश्रांत समरे चिंतया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धास समुपस्थितं दैवतैश्च समागम्य द्रष्टुम् अभ्यागतो रणम् उपगम्य ब्रवीद रामम् अगस्त्यो भगवान् सदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् अरिन्वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावह जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिम् अन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पतिगभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनु वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेतादिवाकरः हरिदश्वः सहस्रार्चि सप्तसप्तिः मरीचिमान् तिमिरो मन्थनः शम्भुः त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरः तपनो यस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यज्योत्सामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीतिप्लवङ्गमः आतपी मण्डली मृत्यु पिङ्गला सर्वतापनः कविः विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गीरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये